श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे षडुत्तरशततमः सर्गः। लक्ष्मणत्यागः। अवाङ्मुखमधोदीनम् दृष्ट्वा सोममिवाप्लुतं राघवं लक्ष्मणो वाक्यं हृष्टो मधुरमब्रवीत्। न संतापं महाबाहो मदर्थं कर्तुमर्हसि, पूर्वनिर्माणबद्धा हि कालस्य गतिरीदृशी। जहि मां सौम्य विश्रब्धं प्रतिज्ञां परिपालय, हीनप्रतिज्ञाः काकुत्स्था प्रयान्ति नरकं नराः। यदि प्रीतिर्महाराजा यद्यनुग्राह्यता मयि, जहि मां निर्विशङ्कस्त्वं धर्मं वर्धय राघव। लक्ष्मणेन तथोक्तस्तु रामः प्रचलितेन्द्रियः, मन्त्रिणः समुपानीय तथैव च पुरोधसम्। अब्रवीच्च तदा वृत्तं तेषां मध्ये स राघवः, दुर्वासोऽभिगमं चैव प्रतिज्ञां तापसस्य च। तच्छ्रुत्वा मन्त्रिणः सर्वे सोपाध्यायाः समासता, वसिष्ठस्तु महातेजाः वाक्यमेतदुवाचः। दृष्टमेतन्महाबाहो क्षयं ते रोमहर्षणं, लक्ष्मणेन वियोगश्च तव राम महायशः। त्यजैनं बलवान् कालः मा प्रतिज्ञां वृथा कृथाः, विनष्टायां प्रतिज्ञायां धर्मोऽपि च लयं व्रजेत्। ततो धर्मे विनष्टे तु त्रैलोक्यं सचराचरं, स देवर्षिगणं सर्वं विनश्येत्तु न संशयः। सत्वं पुरुषशार्दूल त्रैलोक्यस्याभिपालनात्, लक्ष्मणेन विना चाद्य जगत् स्वस्थं कुरुष्वः। तेषां तत् समवेतानां वाक्यं धर्मार्थसंहितं, श्रुत्वा परिषदो मध्ये रामो लक्ष्मणमब्रवीत्। विसर्जये त्वां सौमित्रे मा भूद्धर्मविपर्ययः, त्यागो वधो वा विहितः साधूनां तु भयं समम्। रामेण भाषिते वाक्ये बाष्पव्याकुलितेन्द्रियः, लक्ष्मणस्त्वरितं प्रायात् स्वगृहं न विवेशः। स गत्वा सरयूतीरम् उपस्पृश्य कृताञ्जलिः, निगृह्य सर्वश्रोतांसि निःश्वासं न मुमोचः। अनिश्वसन्तं युक्तं तं सशक्राः साप्सरोगणाः, देवाः सर्षिगणाः सर्वे पुष्पैरभ्यकिरंस्तदा।
अदृश्यं सर्वमनुजैः सशरीरं महाबलं प्रगृह्य लक्ष्मणं शक्रः त्रिदिवं संविवेशः। ततो विष्णोः चतुर्भागम् आगतं सुरसत्तमाः दृष्ट्वा प्रमुदिताः सर्वे पूजयन् समहर्षयः। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे षडुत्तरशततमः सर्गः।